अथ 20 सर्गः। ततः शूर्पणखा घोरा राघवाश्रममागता राक्षसाना च चक्षेतौ भ्रातरौ सह सीतया ते रामम् पर्णशालायामुपविष्टम् महाबलम् ददृशुः सीतया सार्धम् लक्ष्मणेनापि सेवितम् ताम् दृष्ट्वा राघवः श्रीमानागतांस्तांश्च राक्षसान् अब्रवीद्भ्रातरम् रामो लक्ष्मणम् दीप्ततेजसम् मुहूर्तम् भव सौमित्रे सीतायाः प्रत्यनन्तरः इमानस्यावधिष्यामि पदवीमागतानिह वाक्यमेतत्ततः श्रुत्वा रामस्य विदितात्मनः तथेति लक्ष्मणो वाक्यम् राघवस्य प्रपूजयन् राघवोऽपि महच्चापम् चामीकरविभूषितम् चकार सज्यम् धर्मात्मा तानि रक्षांसि चाब्रवीत् पुत्रौ दशरथस्यावाम् भ्रातरौ रामलक्ष्मणौ प्रविष्टौ सीतया सार्धम् दुश्चरम् दण्डकावनम् फलमूलाशनौ दान्तौ तापसौ ब्रह्मचारिणौ वसन्तौ दण्डकारण्ये किमर्थमुपहिंसथ युष्मान् पापात्मकान् हन्तुम् विप्रकारान् महाहवे ऋषीणाम् तु नियोगेन सम्प्राप्तः स शरासनः तिष्ठतैवात्र सन्तुष्टा नोपवर्तितुमर्हथ यदि प्राणैरिहार्थो वो निवर्तध्वम् निशाचराः तस्य तद्वचनम् श्रुत्वा राक्षसास्ते 14 ऊचुर्वाचम् सुसङ्क्रुद्धा ब्रह्मघ्नाः शूलपाणयः संरक्तनयना घोरा रामम् संरक्तलोचनम् परुषा मधुराभाषम् हृष्टा दृष्टपराक्रमम् क्रोधमुत्पाद्य नो भर्तुः खरस्य सुमहात्मनः त्वमेव हास्यसे प्राणान् सद्योऽस्माभिर्हतो युधि काहिते शक्तिरेकस्य बहूनाम् रणमूर्धनि अस्माकमग्रतस्थातुम् किम् पुनर्योद्धुमाहवे एभिर्बाहुप्रयुक्तैश्च परिघैः शूलपट्टिशैः प्राणाम् त्यक्ष्यसि वीर्यम् च धनुश्च करपीडितम् इत्येवमुक्त्वा संरग्धा राक्षसास्ते 14 उद्यतायुधनिस्त्रिंशा राममेवाभिदुद्रुवुः चिक्षिपुस्तानि शूलानि राघवम् प्रति दुर्जयम् तानि शूलानि काकुत्स्थः समस्तानि 14 तावद्भिरेव चिच्छेदशरैः काञ्चनभूषितैः ततः पश्चान्महातेजा नाराचान् सूर्यसन्निभान् जग्राह परमक्रुद्धश्च14 शिलाशितान् गृहीत्वा धनुरायम्य लक्ष्यानुद्दिश्य राक्षसान् मुमोच राघवो बाणान् वज्राणि वशतक्रतुः ते भित्त्वा रक्षसाम् वेगाद्वक्षांसि रुधिरप्लुताः विनिष्पेतुस्तदा भूमौ वल्मीकादिवपन्नगाः तैर्भग्नहृदया भूमौ छिन्नमूला इव द्रुमाः निपेतुः शोणितस्नाता विकृता विगतासवः तान् भूमौ पतितान् दृष्ट्वा राक्षसी क्रोधमूर्च्छिता उपगम्य खरम् सा तु किञ्चित् संशुष्कशोणिता पपात पुनरेवार्ता स निर्यासेव वल्लरी भ्रातुः समीपे शोकार्ता ससर्जनिनदम् महत् सस्वरम् मुमुचे बाष्पम् विवर्णवदना तदा निपातितान् प्रेक्षरणे तु राक्षसान् प्रधाविता शूर्पणखा पुनस्ततः वधम् च तेषाम् निखिलेन रक्षसाम् शशंस सर्वम् भगिनीकरस्य सा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 20 सर्गः।